ओम ओम श्रीमन्नृसिंह विभवे गरुडध्वजाय तापत्रयोपशमनाय पौषधाय कृष्णादृष्टिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमोऽस्तुते माता नृसिंहस्य पिता नृसिंहः भ्राता नृसिंहस्य सखा नृसिंहः द्रविण नृसिंहः स्वामी नृसिंहः सकलं नृसिंहः अग्निर्वशचर्भवा आदित्याय वतेजो भवा विष्णुर्वश्रीमान् भवा ब्रह्मायुरायुर्भवा आयुरायुर्भवा इमे श्रिये सुगन्धे वक्षस्थे पुण्यसृजायमाने सृजायमाने पुण्यपुण्य सृजायमानैः सृजायमाने प्रमोदमाने प्रमोदमाने सृजायमाने सृजायमाने प्रमोदमानैः सृजायमानैः सृजायमानैः प्रमोदमानैर्विमन्यमानैर्विमन्यमाने प्रमोदमाने प्रमोदमानैर्विमन्यमानैः प्रमोदमानैः प्रमोदमानैः अभिमन्यमाने पुत्रे पुत्रैर्विमन्यमानैर्विमन्यमाने पुत्रैः अभिमन्यमानैत्यभिमन्यमानैः पुत्रे पौत्रे पौत्रे पुत्रे पुत्रे पौत्रैः पौत्रैः च पौत्रे पौत्रैः च वर्धतां वर्धतां च वर्धतां वर्धतां दीर्घं दीर्घं वर्धतां वर्धतां दीर्घं दीर्घमायुरायुर्दीर्घं दीर्घमायुः आयुर्जायुः श्रीमन्नृसिंह विभवे गरुडध्वजाय तापत्रयोपशमनाय भौषधाय कृष्णादिवृश्चिकजलाग्निभुजङ्गरोग क्लेशव्ययाय हरये गुरवे नमोऽस्तु श्रीनाथैर् लक्ष्मी नृसिंहस्वामी देवता संपूर्ण अनुग्रहता प्रसाद सिद्धिरस्तो पश्यति पुत्रं पश्यति पौत्रं प्रजया पशुभिर्विधनेर्जायते यस्यैवं विदुषोऽग्निहोत्रं जिह्वति यो जैन एवं वेद शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठति।